Namaste, devotees. The mantra that we are chanting today is a very rare and powerful mantra, and the name of this mantra is Matra Panchaka Mantra. By listening to this powerful mantra, all wishes will be granted, obstacles will be destroyed, success will be obtained, problems will be destroyed, and prosperity will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Shri Matra Devaya Namaha. Ambeti tateti shiveti tasmin प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् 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 प्रसूतिकाले यदवोच उच्चैः
उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच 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 उच्चैः
अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः
अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः
अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः।